ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। सप्तदशोऽध्यायः। सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। श्रद्धात्रयविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। अभिसन्धायतु फलम्। अभिसन्धायतु फलम्। दम्भार्थमपि चैव यत्। दम्भार्थमपि चैव यत्। युज्यते भरतश्रेष्ठ। युज्यते भरतश्रेष्ठ। तैर्यज्ञं विद्धि राजसम्। तैर्यज्ञं विद्धि राजसम्। अभिसन्धायतु फलं दम्भार्थमपि चैव यत्। अभिसन्धायतु फलं दम्भार्थमपि चैव यत्। युज्यते भरतश्रेष्ठ तैर्यज्ञं विद्धि राजसम्। युज्यते भरतश्रेष्ठ तैर्यज्ञं विद्धि राजसम्। अभिसन्धायतु फलं दम्भार्थमपि चैव यत्। युज्यते भरतश्रेष्ठ तैर्यज्ञं विद्धि राजसम्। अभिसन्धायतु फलं दम्भार्थमपि चैव यत्। युज्यते भरतश्रेष्ठ तैर्यज्ञं विद्धि राजसम्। विधिहीनमसृष्टान्नं। विधिहीनमसृष्टान्नं। मन्त्रहीनमदक्षिणम्। मन्त्रहीनमदक्षिणम्। श्रद्धाविरहितं यज्ञम्। श्रद्धाविरहितं यज्ञम्। तामसं परिचक्षते। तामसं परिचक्षते। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम्। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम्। श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम्। श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम्। श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा। देवद्विजगुरुप्राज्ञा। पूजनं शौचमार्जवम्। पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च। ब्रह्मचर्यमहिंसा च। शारीरं तप उच्यते। शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम्। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम्। ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यम्। अनुद्वेगकरं वाक्यम्। सत्यं प्रियहितं च यत्। सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव। स्वाध्यायाभ्यसनं चैव। वाङ्मयं तप उच्यते। वाङ्मयं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं। मनः प्रसादः सौम्यत्वं। मौनमात्मविनिग्रहः। मौनमात्मविनिग्रहः। भावसंशुद्धिरित्येतत्। भावसंशुद्धिरित्येतत्। तपो मानसमुच्यते। तपो मानसमुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः। भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः। भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः। भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।